अथ सूर्यकवचम्। ॐ अस्य श्रीसूर्यकवचमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः, अनुष्टुप् छन्दः, सूर्यो देवता, श्रीं बीजं, ग्रीं शक्तिः, सूं कीलकं, मम सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्धूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित स्वर्णाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिवेष्टितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। अथ कवचम्। घृणिः पातु शिरोदेशं सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुतिं पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु भानुमान् मध्यं पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्थिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। फलश्रुतिः। आदित्यकवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अन्ते ध्यानम्। अनेकरत्नसंयुक्तं सर्वमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियम् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्माभिनेत्राय सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तदानं भगवन् प्रसीद।